ओम श्रीगुरुभ्यो नमः। हरि ओम्। प्राक्कक्षायां मीमांसकमते लाघवं कथमस्ति इत्येवम् अंशमुक्त्वा प्रथमतः चत्वारः कार्यकारणभावाः भवन्ति इत्युक्तं। तदुत्तरकाले एकः एव कार्यकारणभावः भवति इत्यपि निरूपितम्। इदानीं पुनः नैयायिकमते आपादनं क्रियते किञ्च इत्येवम्। किञ्च इति पुनः किमर्थमारब्धम् इति चेत् पूर्वं तावत् भवतां मते अष्टौ कार्यकारणभावाः भवन्ति। मम मते एकः एव कार्यकारणभावः, चत्वारः वा एकः एव वा इत्येवम् उक्तम्। कार्यकारणभावे आधिक्यं न्यूनता अस्ति इति भवन्मते दोषः इत्यंशः प्रतिपादितः। ते एवं वक्तुं प्रभवन्ति नैयायिकाः, यः कार्यकारणभावस्य भेदः सः कथम् उपपाद्यते? प्रकारविशेषभावभेदेन कार्यकारणभावः भिद्यते इत्यंशमादाय एव अत्र पूर्वम् अष्टौ कार्यकारणभावाः उक्ताः। अयमर्थः अत्र अन्वेति, सः अर्थस्तत्र अन्वेति इत्येवं रीत्या समभिव्याहारभेदेन अर्थानाम् अन्वयः अपि तत्र तत्र भिद्यते। तस्मात् कार्यकारणभावानन्त्यमस्ति। मम तु समभिव्याहारः कश्चन भवतु, अन्वयः एकविधः एव भवति इत्यंशः तत्र निरूपितः, सम्बन्धभेदः अस्ति इत्येवं निरूपितम्। इदं नैयायिकेन वारयितुं शक्यते। कथमिति चेत् अनुभवानुसारेणैव अस्माभिः अन्वयः स्वीक्रियते। लोके यथा महतां जनानां नाम महाजनानाम् अनेकेषां महाजनानां यथा अनुभवः अस्ति, तथा शाब्दबोधः उपपादनीयः। एवं लाघवं भवति इत्येवं भवता अनुगमः क्रियते, इदं न युज्यते, इदम् अनुभवारूढं नास्ति। लोके यथा अनुभवः अस्ति, अबाधितः अनुभवः यः अस्ति, तदनुरोधेन अर्थनिर्णयः कर्तव्यः। लोकापेक्षया अन्यत् किमस्ति अर्थनिर्णये? लोकं दृष्ट्वा एव अर्थः निर्णीयते। तत्र अंशस्य बाधः नापेक्षते प्रबलेन प्रमाणेन, अन्यथाप्युपपत्तिः इत्यादि नापेक्षते। यथा इदानीं जलेपि गन्धप्रतीतिरस्ति इति कृत्वा जले समवायसम्बन्धेन गन्धः लोके अनुभवतः सिद्धः अस्ति इति कृत्वा नैयायिकैरपि न स्वीक्रियते। अनुभवानुरोधेन यदस्ति तत् स्वीकार्यमित्यस्य कः अर्थः? प्रमाणान्तरेण बाधः नापेक्षते, अन्यथा उपपत्तिरपि नापेक्षते। इदानीं लोके तावत् अस्माकम् इदानीं तत्र भूमौ स्थितानां क्रिया नास्ति, वृक्षाणां क्रिया नास्ति इति भाति। न कश्चित् वदति वृक्षस्य क्रिया अस्ति इति। वृक्षस्य क्रिया अस्ति इति न कश्चित् वदति, परन्तु अत्र प्रमाणान्तरेण अंशः बाधितः अस्ति। किमर्थम्? भूमिरेव यदि चलति तर्हि भूमौ विद्यमानस्य वृक्षस्यापि क्रिया अस्ति एव। यथा इदानीं याने कश्चित् उपविष्टः, बस् याने उपविष्टः, बस् यानं चलति, बस् मध्ये यदि क्रिया अस्ति, बस् यानस्य अन्तः उपविष्टस्य पुरुषस्यापि क्रिया अस्ति एव, तद् वारयितुं न शक्यते। तद् वृक्षस्यापि क्रिया अस्ति एव, परन्तु लोके तथा प्रतीतिर्नास्ति। वृक्षे क्रिया अस्ति नास्ति इत्यादि प्रतीतिः लोके नास्ति। अतः अयम् अंशः प्रमाणान्तरेण बाधितः अस्ति इति कृत्वा तदस्माभिः स्वीकर्तुं न शक्यते। लोकानुभवः स्वीकर्तुम् अत्र न शक्यते, प्रमाणान्तरेण बाधः अस्ति। भूमिरेव चलति चेत् अत्रत्यः अंशोऽपि तत्र क्रिया अस्ति इति वक्तुं शक्यते। परप्रयुक्तक्रिया अस्ति इति वक्तुं शक्यते, परक्रियाप्रयुक्तक्रिया अस्ति इति वक्तुं शक्यते। इति प्रमाणान्तरेण बाधः। जले तावत् गन्धप्रतीतिः अन्यथाप्युपपद्यते पृथिवीसम्बन्धात्। शुद्धे जले नोपलभ्यते, अनन्तरम् अन्यस्मिन् जले पृथिव्यादि पृथिवीकणसंयुक्ते जले तु उपलभ्यते। तर्हि अन्यथापि उपपादनं कर्तुं शक्यते। इदं जलस्थः गन्धः नास्ति, परन्तु पृथिव्यां विद्यमानः गन्धः अन्यथाप्युपपत्तिरस्ति इति कृत्वा तत्र लोकानुभवस्त्यज्यते। अतः प्रमाणान्तरेण बाधो वा अन्यथा उपपत्तिः यदि वर्तते चेत् अत्र लोकानुभवः क्वचित् त्यज्यते। तदतिरिक्तस्थले
लोकानुरोधेनैव जगति निर्णयः कर्तुं शक्यते। प्रकृते लोकस्य कथम् अनुभवः अस्ति इति चेत् तत्र तेषां तेषाम् अर्थानां यत्र तत्र भानमित्यादि लोके अनुभवः अस्ति। न पचति चैत्रः न पचति इत्यस्मिन् स्थले कृतेः अभावे अन्वयः इष्यते। कः अर्थः? चैत्रः पाकं न करोति, नाम तादृशकृतिः चैत्रस्य नास्ति इत्येव अर्थः लोके प्रतीयते। अतः कृतेः अभावे अन्वयः स्वीक्रियते। यत्र इदानीं अग्निः न स्पृष्टव्यः इति माता बालकस्य कृते वदति, शिशोः कृते वदति, अग्निं मा स्पृश इति किञ्चित् वदति। अस्मिन् स्थले इदानीं बलवदनिष्ठ अननुबन्धित्वस्य अभावे अन्वयः वक्तव्यः, अभावस्य धात्वर्थे अन्वयः वक्तव्यः, तथा लोके प्रतीतिरस्ति। तत्र बालकः एतत् सर्वं तथा गृह्णाति न वा इत्यन्यदेतत्, परन्तु तद्वाक्यं कश्चित् तत्र उपविष्टः वृद्धः अपि श्रोतुं प्रभवति, तस्य कथं बोधो भवति? तस्य वाक्यस्य तस्माद् वाक्यात् कथं बोधो भवति? तदस्माभिश्चिन्तयितुं शक्यते। वृद्धः सर्वं जानाति, तर्हि तत्र अभावस्य धात्वर्थे अन्वयः, अभावे बलवदनिष्ठ अननुबन्धित्वस्य अन्वयः। तर्हि अग्निस्पर्शः यः वर्तते सः बलवदनिष्ठ अनुबन्धी, दाहः भवति शिशोः हस्तस्य, अतः अग्निं मा स्पृश इति वदति। तत्र अभावस्य धात्वर्थे अन्वयः दृष्टः। चैत्रः न पचति इत्यस्मिन् स्थले अभावस्य प्रथमान्तार्थे अन्वयः दृष्टः। कृत्यभाववान् चैत्रः इति वक्तव्यः। कृतेः अभावे अन्वयः, अभावस्य प्रथमान्तार्थे अन्वयः, लोके अनुभवसिद्धः। अग्निं मा स्पृश इत्यत्र तु अभावस्य धात्वर्थे अन्वयः, कृतिः प्रथमान्तार्थे अन्वयति। अयमपि अंशः लोकतः सिद्धः अस्ति। तर्हि लोके जनानां महतामित्यस्य महाजनपरिगृहीतः अयं पन्थाः वर्तते इत्येवम् अभिप्रायेण मया उक्तम्। एवं लोकानुभवः यथा अस्ति तथा शास्त्रज्ञेन तत्र कार्यकारणभावः वक्तव्यः। अस्माभिस्तु नाम नैयायिकैस्तु, अहं नैयायिकपक्षे स्थित्वा वदन्नस्मि, नैयायिकैस्तु तथा लोकानुभवानुरोधेन प्रकारविशेष्यभावः उच्यते, अन्वयः उच्यते। तदेव प्रमाणान्तरेण बाधः नास्ति चेत्, अनन्तरम् अन्यथा उपपत्तिः नास्ति चेत् लोकानुभवोक्तः एव अंशः स्वीक्रियते नैयायिकैः। अतः अस्माभिस्तथा निरूपणं क्रियते। अतः मम कार्यकारणभाव आधिक्यमिति यदस्ति तत् गुणः एव, सः प्रामाणिकः एव। गुणः नाम प्रामाणिकः एव। अत्र भवता दोषारोपः कर्तुं न शक्यते प्रामाणिकत्वात् इत्येव। यथा इदानीं दर्शपूर्णमासस्थले षड्भिर्यागैः स्वर्गः जायते। षण्णां यागानां पूर्वजनकत्वमस्ति, षड् उत्पत्त्यपूर्वाणि कल्प्यन्ते। अत्र इदानीं प्रत्येकं यागस्य तदुत्पत्त्यपूर्वकल्पने गौरवमस्ति। एकः एव धर्मपदार्थ उत्पत्त्यपूर्वपदार्थः भवतु, एकमेव उत्पत्त्यपूर्वं सर्वाणि कर्माणि, सर्वे यागाः षड्यागाः मिलित्वा जनयन्तु इत्यादि कल्पनं न भवति, यतोहि प्रमाणान्तरेण अन्यथा अस्ति। तत्र लोकानुभवः यथा भवति, तत्र लोकानुभवः इत्यपेक्षया पदं तथा वर्तते। प्रत्येकं उत्पत्तियागस्य पार्थक्येन विद्यमानत्वात् पृथक् पृथगेव तत्र उत्पत्त्यपूर्वं कल्पनीयं। नैरपेक्षेण करणत्वश्रवणमेव उत्पत्त्यपूर्वभेदकः अस्ति। तर्हि प्रत्येकम् उत्पत्तिवाक्ये नैरपेक्षेण करणत्वमस्ति इति कृत्वा उत्पत्त्यपूर्वं भिन्नं भिन्नमिति स्वीक्रियते। अत्र प्रमाणमस्ति इति कृत्वा तथा स्वीक्रियते। अतः अनेके कार्यकारणभावाः मीमांसकेनापि क्वचित् स्वीक्रियते एव प्रमाणमस्ति चेत्। अस्माकमपि अत्र प्रमाणमस्ति लोकानुभवः। अतः अस्माभिः अष्टौ कार्यकारणभावाः स्वीक्रियन्ते चेदपि अत्र आपादनं कर्तुं न शक्यते। लोकानुभवः इति तत्र महती मूलभूता युक्तिरस्ति। लोकानुभवानुरोधेन अस्माभिरयम् अंशः स्वीक्रियते इति नैयायिकः कदाचित् पूर्वोक्ते अंशे आक्षेपं कुर्यात्। भवतां मते एकः एव कार्यकारणभावः, अस्माकं मते अष्टौ कार्यकारणभावः इत्यादि न चिन्त्यं लोकानुभवानुरोधेन अस्माभिः अत्र अयम् अंशः निरूप्यमाणः अस्ति। तस्मात् मम मते भवता दूषणं कर्तुं न शक्यते। अष्टौ कार्यकारणभावाः इति दूषणं कर्तुं न शक्यते इति यदि नैयायिकः ब्रूयात्, अनुभवानुरोधेन अयं पक्षः अस्ति इति यदि ब्रूयात्, तत् किञ्च इत्यारब्धम्।
अन्यद्दूषणमुच्यते किं निषिद्धे इष्टसाधनत्वबोधवशात् सर्गकल्पनापत्तिः निषिद्धं यत्किञ्चित् कर्म तत्रापि इष्टसाधनत्वबोधः नैयायिकेन उच्यमानः अस्ति तत्र इष्टसाधन नत्वं धात्वर्थेव अन्वयति द्वितीयकार्यकरणभावे अयमंशः उक्तः नय नयसमभिव्याहृत लिङ्गर्थ बलवदनिष्ठ अननुबन्धित्वातिरिक्त लिङ्गर्थप्रकारकशाब्दबोधे धातुजन्योपस्थितिः कारणम् नयसमभिव्याहारः अस्ति लिङ्गर्थोऽपि अस्ति नाम नयि लिङ् इत्येतदुभयमस्ति न कलञ्चं भक्षेत् इति वाक्यं बलवदनिष्ठानुबन्धित्वातिरिक्तः अर्थः इत्यनेन इष्टसाधनत्वं कृतिसाध्यत्वं तयोः धात्वर्थे अन्वयः तादृशप्रकारकशाब्दबोधे धातुजन्योपस्थितिः कारणम् इत्यनेन धात्वर्थे अन्वयः इत्यंशः उक्तः नैयायिकेन तर्हि निषेधस्थले इष्टसाधनत्वस्य धात्वर्थे अन्वयः अस्ति तर्हि वेदः एव कलञ्जभक्षणे इष्टसाधनत्वं बोधयति इत्यंशः आगतः अयम् अंशः वेदेन बोधितत्वात् कथञ्चित् अयम् अंशः समर्थनीयः तर्हि तत्र स्वर्गः कल्पनीयः इति स्यादित्यापादनं दीयते न कलञ्जं भक्षेदित्यत्र भक्षणे बलवदनिष्ठ अनुबन्धित्वबोधेऽपि इष्टसाधनत्वस्यापि विधिना बोधितत्वात् तस्य च लोकावगततृप्तिसाधनत्वमादाय निर्वाहे वैयर्थ्यापत्तेः भवन्मते विसृजिन्यायेन स्वर्गकल्पनापत्तिः इत्येवं न कलञ्जं भक्षेदित्यस्मिन् स्थले यद्यपि भक्षणे बलवदनिष्ठ अनुबन्धित्वबोधेऽपि अननुबन्धित्वं विध्यर्थः स च अभावे अन्वेति नयर्थे अभावे अन्वेति अभावः धात्वर्थे अन्वेति इति कृत्वा बलवदनिष्ठ अनुबन्धित्वबोधः भक्षणे जातः भक्षणं बलवद् अनिष्ट अनुबन्धि बलवदनिष्टं मरणादिकं न क्षन्तव्यः नरकादिकं बलवदनिष्टं नरकादिकं अथवा अधर्मो वा प्रत्यवायो वा तद् अनुबन्धित्वं तज्जनकत्वं भक्षणस्य अस्ति इत्यंशः तत्र यद्यपि बोधितः नरकसाधनत्वं प्रत्यवायसाधनत्वं वा यद्यपि अत्र बोधितमस्ति विधिना तथापि इष्टसाधनत्वस्यापि विधिना बोधितत्वात् इष्टसाधनत्वमपि विधिना बोधितं यथा प्रत्यवायसाधनत्वं विधिना बोधितं तद्वदिष्टसाधनत्वापि विधिना बोधितमस्ति तर्हि विधिः कदाचिदपि ज्ञातमंशं न बोधयति अज्ञातमेव अंशं बोधयति तस्य च अतः उच्यते तं मनसि निधाय उच्यते तस्य च लोकावगततृप्तिसाधनत्वमादाय निर्वाहे वैयर्थ्यापत्तेः लोकावगता तृप्तिः इत्यनेन कलञ्जभक्षणेन जायमाना तृप्तिः कलञ्जभक्षणेनापि काचन तृप्तिः भवति विजातीयतृप्तिर्भवति भक्षण तादृश रसास्वादः विजातीयरसास्वादः भविष्यति तादृशविजातीयरसास्वादेन तृप्तिविशेषः पुरुषस्य जायते इत्येवम् अतः तृप्तिसाधनत्वम् अस्य अवधारितं लोकावगतं यत् तृप्तिसाधनत्वम् इति भवतु लोकावगता या तृप्तिः इति मास्तु लोकावगतं यत् तृप्तिसाधनत्वं तृप्तिः इष्टं तादृश इष्टसाधनत्वं लोकतः एव अवधारितमस्ति नाम विजातीयरुच्यास्वादः रुच्यास्वादो नाम तादृशविजातीयरसास्वादः रसानुभवः तादृशरसानुभवसाधनत्वं कलञ्जभक्षणस्य अस्ति एव इति तादृश इष्टसाधनत्वमादाय लोकावगततृप्तिरूपं यदिष्टं तत् साधनत्वमादाय तस्य च निर्वाहे क्रियमाणे तस्य च नाम इष्टसाधनस्य विधिबोधित इष्टसाधनत्वस्य यदि निर्वाहः क्रियते तर्हि वैयर्थ्यापत्तेः अयम् अंशः लोकेनैव अवधारितः अस्ति विधिना किमर्थमुच्यते इति वैयर्थ्यं स्यात् विधिना अयमंशः बोद्धमनसनिधेयः विधिना अज्ञातज्ञाप्यः एव कश्चन अंशः उच्यते इति अन्यत्रापि यजेतस्वर्गकामः इत्यत्र स्वर्गसाधनत्वं विधिना उच्यमानं प्रमाणान्तरेण केनापि न गृहीतमस्ति अतः तत्र इष्टसाधनत्वमिति विधिना बोध्यमानं नियमेन अज्ञातज्ञाप्यत्वस्वरूपमस्ति ज्ञाप्यम् अस्ति सर्वत्र तद्वत् अत्रापि अज्ञातज्ञाप्यमित्येव वक्तव्यम् अतः लोकावगततृप्तिसाधनत्वमादाय तस्य निर्वाहः कर्तुं न शक्यते वैयर्थ्यमापद्येत
अतः भवन्मते विश्वजिन्यायेन स्वर्गकल्पनापत्तिः। इष्टसाधनत्वं विधिना बोधितम्। इष्टं किं? लौकिकम् इष्टं स्वीक्रियते चेत् तत्र अनुपपत्तिरस्ति, वैयर्थ्यं स्यात् लोकावगतत्वादेव। अतः तत्र स्वर्गः कल्प्यते विश्वजिन्यायेन। विश्वजिन्यायेन इत्यस्य अयमर्थः। विश्वजिता यजेत इति वाक्यमस्ति। तत्र फलं न श्रुतं। तस्मिन् वाक्ये फलबोधकशब्दो नास्ति। तर्हि अत्र कथं यागानुष्ठानं कर्तुं शक्यते? यजेत इति विधिना इष्टसाधनत्वम् उक्तमस्ति। इष्टविशेषः कः इति तु तत्र न ज्ञायते, फलबोधकशब्दो नास्ति। तर्हि विधिना इष्टसाधनत्वं बोधितं। तत्र इष्टं किम् इति जिज्ञासायां लोकावधारितं किञ्चित् इष्टं, यथा यागस्य किं साधनत्वम् अस्ति? यागो नाम तादृश इच्छाविशेषः। तादृश इच्छाविशेषेण सत्त्वनिवृत्तिर्भवति। तर्हि निवृत्तिसाधनत्वमेव अत्र स्वीक्रियताम्। स्वत्वनिवृत्तिरेव फलं। विश्वजिद्यागस्य स्वत्वनिवृत्त्यादिकं फलम् इत्यादि नोच्यते। लोकावगतम्यदिष्टं तत्साधनत्वम् इत्यादि नोच्यते। अस्तु, विश्वजिद्यागः क्रियते चेत् लोके प्रतिष्ठा भवति। अयं पुरुषः बहु यागं कृतवान्, विश्वजिद्यागं कृतवान्, बहु यागः अनेन अनुष्ठितः इत्येवमस्य कीर्तिर्भविष्यति, प्रतिष्ठा भविष्यति। तद्वा भवतु, तदपि तत्र अस्माभिः न स्वीक्रियते, नैयायिकेनापि न स्वीक्रियते। विश्वजिद्यागः दिनकर्यादौ उक्तः एव अस्ति। अतः नैयायिकानामपि विश्वजित्स्थले स्वर्गकल्पनम् इष्यते एव। तत्र मङ्गलस्य किं फलं? स्वर्गः। विश्वजिन्यायेन स्वर्गः फलं भवतु इत्येवं काचन शङ्का तत्र अस्ति। मुक्तावली दिनकर्यादिषु अस्ति। अतः विश्वजित् स्थले स्वर्गः एव कल्प्यते इति नैयायिकस्यापि इष्टम्। अतः तत्र लोकावगतकीर्तिः, प्रतिष्ठा वा यागानुष्ठानेन प्रतिष्ठा लभ्यते। यागानुष्ठानेन स्वत्वनिवृत्तिर्भवति, यागानुष्ठानेन कीर्तिर्भविष्यति इत्येवम्। अथवा यागानुष्ठाने सति ऋत्विग्भ्यः दक्षिणादानं कर्तव्यं। ते सर्वेपि तृप्ताः ऋत्विजः तस्य श्लाघनं कुर्वन्ति। धनं दत्तं किल इति श्लाघनं कुर्वन्ति। तादृशश्लाघनसाधनत्वं परम्परया दक्षिणादानं द्वारीकृत्य यागस्याप्यस्ति। अतः तद् भवतु इत्येवं न चिन्त्यं। लोकावगतं यद्यदिष्टं तत् साधनत्वमादाय विश्वजिता यजेत इत्यत्र आख्यातेन नाम विधिना बुध्यमानमिदिष्टसाधनत्वं, विधिप्रत्ययेन बुध्यमानमिदिष्टसाधनत्वं, तस्य निर्वाहः तत्र न क्रियते। नैयायिकेनापि न क्रियते। स्वर्गः अतिरिक्तः कल्प्यते एव तैः अपि। किमर्थं? विधिप्रत्ययेन इष्टसाधनत्वं बोधितं। तदिष्टं लोकावगतं स्वीक्रियते चेत् अज्ञातज्ञाप्यत्वम् इति विधेः यः स्वभावः, ज्ञापकत्वम् इति विधेः यः स्वभावः, सः भग्नो भवति। अतः तत्र स्वर्गः इष्टम् इत्येवं कल्प्यते। सत्यं। तर्हि अत्रापि तथा कल्प्यताम्। भक्षयेत् इति विधिः अस्ति, इष्टसाधनत्वं बुद्धं, लोकावगत इष्टसाधनत्वमादाय निर्वाहः न भवति। अतः अत्र विश्वजिन्यायेन स्वर्गरूप इष्टः कल्पिताम्, इष्टः कल्पनीयः इत्येवम्। अतः येन इष्टसाधनत्वं सम्यक् निर्वोढुं शक्यते। इष्टसाधनत्वस्य अज्ञातज्ञाप्यत्वांशः रक्षितो भवति। अतः यतोहि भक्षणस्य स्वर्गसाधनत्वमस्ति इति न गृहीतं। लोकावगततृप्तिसाधनत्वं भवतु नाम स्वर्गजनकत्वमस्ति इति तु न गृहीतम्। अतः विश्वजिन्यायेन स्वर्गकल्पनापत्तिः भवन्मते इत्येव। ननु यदि एवं स्वर्गः कल्प्यते, प्रत्यवायद्वारा नरकमपि भवति इत्युच्यते, स्वर्गजनकत्वमप्यस्ति, तर्हि एकमेव कर्म स्वर्गमपि सम्पादयति नरकमपि सम्पादयति, इदं कथं स्यात् इत्येवं प्रश्नः स्यात्। तदर्थमुच्यते तदधिकस्यैव नरकस्य कल्पना न बलवदनिष्ठ अनुबन्धित्वविरोधः। तत्र बलवदनिष्ठ अनुबन्धित्वम् इत्यनेन प्रत्यवायजनकत्वं नरकजनकत्वम् अवधारितं। तर्हि युष्माभिः स्वर्गकल्पना कर्तुं न शक्यते। विरोधः अस्ति किल। स्वर्गमपि जनयति नरकमपि जनयति एकमेव कर्म इति कथं स्यात् इति तत्र उच्यते। बलवदनिष्ठ अनुबन्धित्वा अनेन सह नरकजनकत्वा अनेन सह बलवदनिष्ठं नरकं तदनुबन्धित्वं जनकत्वं। नरकजनकत्वस्य स्वर्गजनकत्वेन सह यः विरोधः एकस्यैव कर्मणः नरकजनकत्वं स्वर्गजनकत्वम् इत्येवम् उभयम् आपन्नं,
अत्र यः विरोधः भाति सः विरोधः परिहर्तुं शक्यते। कथं? तदधिकस्यैव नरकस्य कल्पना। यावान् सर्गः लभ्यते तदपेक्षया अधिकतया नरकं लभ्यते इत्येवं। स्वर्गो नाम सुखविशेषः, देशविशेषः इति वा स्वीक्रियताम्, उभयथापि वक्तुं शक्यते। यदि स्वर्गः देशविशेषः तर्हि एतावत् कालपर्यन्तम् अस्मिन् देशे विजातीये देशे तस्य वासः भवति इति कल्पनीयम्। उदाहरणार्थं कलञ्जभक्षणं क्रियते चेत् एकदिनपर्यन्तं तस्य स्वर्गः लभ्यते इत्येवं। तदधिकस्यैव नरकस्य कल्पनात् एकदिनपर्यन्तं स्वर्गे वासः लभ्यते, परन्तु तदधिकं नरकं लभ्यते, नाम 10 दिनपर्यन्तं नरके वासः कर्तव्यः भवति इत्येवं देशविशेषमादाय। यदि स्वर्गो नाम सुखविशेषः तर्हि एतावत् कालपर्यन्तं निरवच्छिन्नं सुखं, नाम दुःख असम्भिन्नं, दुःख असमानाधिकरणं सुखं लभ्यते। पूर्वोक्तैरित्येव वक्तव्यम्। एकदिनपर्यन्तं दुःख असमानाधिकरणं सुखं यद्वर्तते तद् लभ्यते, तादृशः स्वर्गः लभ्यते। एकदिनपर्यन्तम् आन्तं तथा सुखं तस्य पुरुषस्य लभ्यते। नरकन्तु सुख असमानाधिकरणम् एकमपि सुखं नास्ति। तादृशसुखेन सह अत्यन्तम् असमानाधिकरणीभूतं नरकं 10 दिनपर्यन्तं लभ्यते इत्येवम्। अतः पुरुषस्य निवृत्तिः वक्तुं शक्यते। अन्यथा स्वर्गजनकत्वम् अस्ति चेत् सर्वे पुरुषाः कलञ्जभक्षणे प्रवर्तेयुः, तेषां प्रवृत्तिः स्यात्। अतः अधिकतया नरकः कल्प्यते। यतोहि न कलञ्जं भक्षेत् इत्यनेन निवृत्तिरपि वक्तव्या अस्ति। निवृत्तिः इदानीं स्वर्गजनकत्वम् अस्ति चेत् जनाः तत्र प्रवर्तन्ते इत्यापत्तिः। जनानां निवृत्तिः सम्पादनीया, न तु प्रवृत्तिः। अतः तत्र नरके आधिक्यं कल्पयामः, येन जनानां निवृत्तिरपि उपपादिता भवति। स्वर्गजनकत्वं किमर्थमिति चेत् विधिनैव इष्टसाधनत्वं बोधितं, तस्य निर्वाहः कर्तव्यः अस्ति। अज्ञातज्ञाप्यत्वमस्ति तस्य निर्वाहः कर्तव्यः, तदर्थं स्वर्गः कल्पितः। अतः एकदिनपर्यन्तं स्वर्गः लब्धश्चेदपि 10 दिनपर्यन्तं सुख अत्यन्त असमानाधिकरणीभूतं यद्दुःखं तल्लभ्यते इति कल्प्यते चेत् शिष्टानां तत्र एकं दिनं सुखं परन्तु 10 दिनपर्यन्तं दुःखं भवति, तर्हि मास्तु इति विचिन्त्य जनाः तस्मात् निवर्तन्ते। अतः बलवदनिष्ठ अनुबन्धित्वेन सह स्वर्गकल्पनस्य विरोधो नास्ति। अतः एकस्यैव पदार्थस्य स्वर्गजनकत्वमपि भवतु नरकजनकत्वमपि भवतु। लोकेपि मधुविषसम्पृक्तान्नभोजनस्य उभयथापि अस्ति। यस्मात् तत्र मधुसम्पर्कः अस्ति तस्मात् इष्टसाधनत्वमप्यस्ति, यस्माद् विषमपि सम्पृक्तमस्ति तस्मात् मरणसाधनत्वमप्यस्ति। परन्तु यादृशतृप्तिर्भवति मधुभक्षणेन तदपेक्षया अधिकः द्वेषः मरणे अस्ति। मरणं भवति चेत् किम् एतादृशतृप्त्या, तस्मात् तत्र जनाः निवर्तन्ते तस्मात् कर्मणः। नाम तादृश मधुविषसम्पृक्तान् भोजनान् निवर्तन्ते। अत्र सम्यक् दृष्टान्तः वक्तुं शक्यते। एकमेव कर्म तत् इष्टमपि जनयति अनिष्टमपि जनयति। मधुविषसम्पृक्तान्नभोजनं तृप्तिमपि जनयति, अनन्तरं मरणाद्रूप अनिष्टमपि जनयति। अतः अनयोर्विरोधो नास्ति। तत्र यादृशी तृप्तिः तदपेक्षया अधिकम् एतदस्ति, किमस्ति, मरणमस्ति, नाम मरणे द्वेषाधिक्यम् अस्ति। तद्वदत्र स्वर्गापेक्षया अधिकस्यैव नरकस्य कल्पनात्। मधुविषसम्पृक्तान्नभोजनं दृष्टान्तः, तत्र उभयजनकत्वमस्ति। पुरुषाभिप्रेत इष्टजनकत्वमप्यस्ति अनिष्टजनकत्वमप्यस्ति, परन्तु इष्टापेक्षया अनिष्टम् अधिकम् इत्येवं तद्विचिन्त्य जनाः तस्मात् निवर्तन्ते। तद्वदत्रापि वक्तुं शक्यते बलवदनिष्ठ अनुबन्धित्वेन सह विरोधो नास्ति। तर्हि विधिना इष्टसाधनत्वं बोधितमस्ति इति कृत्वा नैयायिकमते स्वर्गः कल्पनीयः स्यादेवं तत्र नेष्यते तेषां, परन्तु तथा आपद्यते तैः यथा निरूप्यमाणमस्ति एवम् आपत्तिरस्ति तेषाम् इत्येवम् इति एकः अंशः। तृतीयांशः एकः अंशः नाम बलवदनिष्ठ अनुबन्धित्वम् अननुबन्धित्वस्य अभाव्यन्वयः अभावः धातुरर्थेऽन्वयति इति एकः अंशः निरूपितः। इष्टसाधनत्वमादाय विचारः कृतः। अपरः अपि शक्यार्थः अस्ति विधेः विधिप्रत्ययस्य कृतिसाध्यत्वमिति।
कृतिसाध्यत्वं सर्वत्र लोकतः गृहीतमेव अस्ति। तर्हि तत्र किम् उन्नीयते? तत्र किं स्वर्गादिकम् उन्नीयते वा? कृत्यासाध्य अत्र कृतिसाध्यत्वमिति चेष्टा सर्वापि कृतिसाध्या भवत्येव। तर्हि अत्र किम् उन्नीयते इति चेत् तत्र किमपि उन्नेतुं न शक्यते इति कृत्वा तथैव स्वीक्रियते। अत एव यत्र कृतिसाध्यत्वबोधेन कथञ्चिदपि वैयर्थ्यपरिहारः तत्र लोकसिद्धानुवादकत्वमपि नानुपपन्नम्। सम्यक् उक्तं। कृतिसाध्यत्वबोधे सर्वत्र इदानीं चेष्टासु कृतिसाध्यत्वं लोकतः एव अवधारितमस्ति। सर्वापि चेष्टा कृत्य साधयितुं सर्वापि चेष्टा नाम शरीरजन्या क्रिया सा कृत्य सम्पादयितुं शक्यते। सर्वा इति यदि आक्षेपः भवति चेत् सामान्यतः यागादिरूपिणी क्रिया या वर्तते सा कृत्य सम्पादयितुं शक्यते इत्येव। तर्हि कृतिसाध्यत्वबोधः भक्षणादिकमपि कृत्य साधयितुं शक्यते। अतः एतेषु सर्वेष्वपि स्थलेषु कृतिसाध्यत्वबोधः यः जायमानः अस्ति सः अज्ञातं न विषयीकरोति, ज्ञातमेव अंशं विषयीकरोति। अतः अस्मिन् अंशे विधेः अज्ञातज्ञापकत्वस्य भङ्गः अस्ति। कस्य परिहारः कर्तव्यः इति चेत् कथञ्चिदपि तस्य परिहारः वक्तुं न शक्यते। किम् उन्नीयते? अत्र किमपि उन्नेतुमेव न शक्यते। इष्टसाधनत्वमासीत् चेत् इष्टं किम् एवं किञ्चित् वक्तुं शक्यते। अत्र तु कृतिः एव कण्ठतः उक्ता अस्ति। कृतिसाध्यत्वं, कृतिजन्यत्वं, कृतिप्रयुक्तत्वम् इत्यंशः कण्ठतः उक्तः अस्ति। तर्हि तत् किमपि कर्तुं न शक्यते इति। अतः कथञ्चिदपि तत्र वैयर्थ्यपरिहारः वक्तुं न शक्यते। कथञ्चिदपि वक्तुं न शक्यते। किञ्चित् कल्पयित्वा इत्यादि अपि वक्तुं न शक्यते। तस्मात् तत्र लोकसिद्ध अनुवादकत्वमपि नानुपपन्नम्। लोकसिद्ध अनुवादकत्वं नाम लोकतः यः अंशः अवधारितः तदेव अत्र अनूद्यते इत्येव स्वीक्रियते। अत्र किञ्चित् कल्पयितुं न शक्यते इत्येवम्। अतः न अनुपपन्नम्। अत्र वैयर्थ्यपरिहारः कथञ्चिदपि वक्तुं न शक्यतेति कृत्वा लोकसिद्ध अनुवादकत्वं स्वीक्रियते कृतिसाध्यत्वस्थले। तथा इष्टसाधनत्वस्थले युष्माभिर्न शङ्क्यम्। अत्र परिहारः कर्तुं शक्यते, वैयर्थ्यस्य परिहारः कर्तुं शक्यते विश्वजन्यायद्वारा। तत्र विरोधोऽपि नास्ति। अधिकमेव नरकं स्वीक्रियते इति कृत्वा तत्र विरोधोऽपि नास्ति। अतः अत्र वैयर्थ्यपरिहारः सुलभतया कर्तुं शक्यते इष्टसाधनत्वस्थले। कृतिसाध्यत्वस्थले कर्तुं न शक्यते चेदपि मास्तु, इष्टसाधनत्वस्थले कर्तुं शक्यते वैयर्थ्यपरिहारः, तर्हि कर्तव्यः एव इत्येवम् अभिप्रायेण भवन्मते तत्र स्वर्गकल्पनापत्तिः इत्येवम् अभिप्रायः उक्तः। अत्र कथञ्चिदपि इत्यत्र एवं वक्तुं शक्यते। कृतिसाध्यत्वमित्यनेन कृतिनिरूपितं जन्यत्वं विवक्षितं वा अथवा कृत्या भवता अयमंशः साधनीयः इति एवं प्रेरणा विवक्षिता वा इत्येवम्। तत्र अयं यः कृत्यप्रत्ययः अस्ति सः द्वेधापि अर्थं बोधयितुं प्रभवति। कार्यम् इत्यस्य कः अर्थः? जन्यमित्यर्थः। कार्यम् इत्यस्य जन्यमिति नैयायिकरीत्या चिन्तयामश्चेत् कार्यकारणभावः इत्यत्र जन्यमित्यर्थः। अपरत्रापि कार्यशब्दप्रयोगः दृश्यते। विचारः वेदवाक्येषु कार्यः न सूत्रेषु इति किञ्चित् वार्तिकमस्ति। वार्तिकम् आनुपूर्व्य न स्मर्यते। वेदवाक्येषु विचारः कार्यः। अत्र कार्यशब्दस्य ध्वनिः ईषत् अन्यादृशः अस्ति, अर्थः ईषत् अन्यथा अस्ति। घटः इति कार्यं, घटः इति कपालस्य कार्यं, वेदवाक्येषु विचारः कार्यः। अत्र ईषदर्थे भेदः अस्ति। घटः कार्यम् इत्यत्र घटः कपालेन जायते, जन्यते इत्येव, जन्यते इति लट्लकारेण तत् तस्य कार्यं तद् जन्यते। अत्र वेदवाक्येषु विचारः कर्तव्यः कार्यः इत्यस्य, वेदवाक्येषु विचारः कार्यः इत्यस्य वेदवाक्यानां विचारः कर्तव्यः इत्येवम् अर्थः। वेदवाक्यस्य विचारं कुर्यात् इत्यर्थः। कपालस्य घटः कार्यमित्यत्र कपालेन घटः जन्यते, जायते इत्यर्थः। लट्लकारेण भविष्यति तस्य विवरणम्।
वेदवाक्येषु विचारः कार्यः इत्यत्र वेदवाक्यानां विचारः कर्तव्यः, वेदवाक्यानां विचारं कुर्यात् इत्येवं विधिप्रत्ययेन तत्र विवरणं भवति। तर्हि एकत्र कार्यम् इत्यत्र लट्लकारेण विवरणं, सिद्धवाक्यं तज्जातम्। एकत्र कार्यः इत्यस्य स एव शब्दः अस्ति, लिङ्गभेदः अस्ति, परन्तु तत्र अन्यथा उच्यते। किमिति? कुर्यात् इत्येवं विधिप्रत्ययेन इदं कार्यवाक्यं जातम्, इदं साध्यवाक्यं जातम्। एकं सिद्धवाक्यम्, एकं साध्यवाक्यं जातम्। तर्हि तद्वदत्रापि साध्यमित्यस्य जन्यमित्यर्थो वा अथवा साधनीयम् इत्यर्थो वा, साधये कृत्या भवता साधये अंशो वा, नाम अत्र आज्ञा अस्ति वा इत्यपि अंशः कदाचित् भायात्। आज्ञा नाम इदानीम् उच्यते अनेन केन गुरुणा गामानय इत्यदि उच्यते, तर्हि तस्य इच्छा भवतु मा वा भवतु, तेन आनेतव्यमेव। भवता कृत्य अयमंशः साधनीयः, भवान् पठेत् इत्युक्तं चेत् तस्य इच्छा भवतु मा वा भवतु, तेन कृत्य अयमंशः साधनीयः भवति इत्येवम्। तत्र इच्छा अस्ति न वा इत्यादि न चिन्त्यम् इति। तद्वत् अत्र कृत्या भवता अयमंशः साधनीयः इत्यपि कदाचित् स्यात्। तर्हि तथा अर्थः भवतु वेदस्य। कृतिसाध्यत्वम् इति कृतिजन्यत्वम् इत्यर्थः यदि उच्यते, तर्हि अयमंशः लोकतः अवधारितः, तस्य अर्थस्य बोधः मास्तु। कृतिसाध्यत्वम् इत्यस्य एवमर्थः भवतु वैयर्थ्यपरिहारार्थं किमिति कल्पयामः। कृत्या अयमंशः भवता साधनीयः, इच्छा अस्ति नास्ति उभयथापि भवता अयमंशः साधनीयश्च साधनीयः, तावदेव इति यदि कृतिसाध्यत्वम् इत्यस्य अर्थः। मया उक्तं साध्य कार्य इति शब्दस्य यथा द्वेधा विवरणं भविष्यति, जन्यते इति कृत्वा कार्यमिति उच्यते, अथवा कुर्यात् विचारः कार्यः, विचारं कुर्यात् इत्यर्थः। तद्वत् कृत्या अयमंशः साधनीयः, कृत्या साधयेत् इति कृतिसाध्यं, कृत्या यमंशं साधयेत् तत् कृतिसाध्यं भवति। सम्यक्। तर्हि कृत्या अयमंशः साधनीयः इति विधिः वदन्नस्ति। विधिप्रत्ययः किं वदन्नस्ति? कृत्या अयमंशः भवता साधनीयः, भवताम् इच्छा नास्ति चेद् अपि भवता कृत्या अयमंशः साधनीयः, मया उक्तं चेत् कर्तव्यमेव इत्येवम् आज्ञा भवतु। अयमंशः लोकतः न गृहीतः अस्ति, नाम तत्र सामान्यतः जनाः कथं प्रवर्तन्ते, इच्छा अस्ति चेत् प्रवर्तन्ते, अन्यथा न प्रवर्तन्ते। तत्र इच्छा अस्तु मास्तु उक्तत्वात् कर्तव्यम् इत्येवं भवतु। कृतिसाध्यत्वं नाम अयमर्थः भवतु। इदानीं लोकावगतकृतिसाध्यत्वमिति किञ्चिन् नास्ति। तत्र जन्यजनकं भावं प्रवेश्य कृतिसाध्यत्वं लोकतः अवधारितं, तस्य वैयर्थ्यपरिहारः कथञ्चिदपि कर्तुं न शक्यते चेदपि कृतिसाध्यत्वस्य अर्थः एव ईषदन्यथा क्रियते चेत् तत्र वैयर्थ्यपरिहारः कर्तुं शक्यते किल। अतः विधिः जन्यजनकभावं वदति वा? न वदति, तस्य अपेक्षा नास्ति, लोकतः एव अवधारितं, सर्वत्र लोकतः अवधारितम्। अतः विधिः प्रेरणां कुर्वन्नस्ति, नाम अत्र प्रवृत्तिः भवताम् इच्छानुरोधेन प्रवृत्तिरिति, भवदीय इच्छानुरोधेन प्रवृत्तिरिति न उक्तत्वात् भवता कर्तव्यम् इत्यंशः वेदेन उच्यमानः अस्ति, विधिप्रत्ययेन उच्यमानः अस्ति कृतिसाध्यत्व बोधसम्पादनद्वारा। इत्येवं भवतु वैयर्थ्यपरिहारः कर्तुं शक्यते किल। कृतिसाध्यत्वस्थलेपि वैयर्थ्यपरिहारः कर्तुं शक्यते किल। तर्हि ग्रन्थकारः कथञ्चिदपि वैयर्थ्यपरिहारः न भवति इति कथं वदति इति प्रश्नः स्यात्। तत्र एवं वक्तुं शक्यते, नकलञ्जं भक्ष्य, अन्यत्र तावत् तथा यजेत इत्यादौ तथा वक्तुं शक्यते। यजेत इत्यत्र नित्यनैमित्तिकस्थले तथा वक्तुं शक्यते चेदपि काम्यस्थले श्रमः भवति, निषेधस्थलेपि श्रमः अस्ति। काम्यस्थले कथं श्रमः इति चेत् स्वर्गकामः यजेत इत्युक्तम्। यदि स्वर्गविषयिणी कामना अस्ति, यदि शब्दः नास्ति तथापि तात्पर्यं किमस्ति? स्वर्गकामः यजेत इत्येवं। तत्र स्वर्गकामः यः पुरुषः, स्वर्गविषयककामनावान् यः पुरुषः, तेन अयं यागः कृत्या साधनीयः इत्येवम् अंशः उक्तः। यदि विधिना इष्टसाधनत्वं बोधितं, कथमस्ति स्थितिः? एतद्वाक्यात् पूर्वं स्थितिः कथं भवति? पुरुषस्य पूर्वमेव इच्छा अस्ति,
मया स्वर्गः लब्धव्यः इत्येवम् इच्छा अस्ति, परन्तु मार्गः न ज्ञायते, मार्गो नाम उपायः न ज्ञायते। कथं स्वर्गः लम्बनीयः इति न ज्ञायते। वेदः बोधयति यागः क्रियते चेत् स्वर्गो लभ्यते। इष्टसाधनत्वं विधिप्रत्ययेन उक्तम्। इष्टः स्वर्गः, तत् साधनत्वं यागस्य अस्ति इति विधिना बोधितमस्ति नैयायिकरीत्या। तर्हि विधिप्रत्ययेन इष्टसाधनत्वबोधो जातः। पुरुषस्य इच्छापूर्वमेव अस्ति, यतो हि स्वर्गकामः इत्येव निरूपणं वेदे अस्ति। स्वर्गविषयककामनावान् पूर्वमेव कामना अस्ति, उपायज्ञानमपि जातं, सः प्रवर्तते एव। किमर्थं भवता कृत्य अयमंशः साधनीयः इति विशेषतः वक्तव्यं। कृत्य अयमंशः साधनीयः इति क्व वक्तव्यं? यत्र विशेषतः छात्राणां प्रवृत्तिर्नास्ति, न प्रवर्तन्ते, तत्र भवताम् इच्छा भवतु मा भवतु, भवता पठनीयमेव इत्येवम् आज्ञा वक्तुं शक्यते। नित्यस्थले केषाञ्चित् इच्छा न भवति सन्ध्यावन्दनानुष्ठाने, तत्र वक्तव्यम् आहारः सन्ध्यामुपासीत, कालः आगतश्चेत् सन्ध्याकालः आगतश्चेत् भवताम् इच्छा भवतु मा वा भवतु, भवता सन्ध्यावन्दनं कर्तव्यमेव इति वक्तव्यम्। तत्र तावत् स्वर्गकामः, स्वर्गः लभ्यते, स्वर्गकामः इत्येव निर्देशः अस्ति। यस्य इच्छा अस्ति सः स्वयं प्रवर्तते एव। इष्टसाधनत्वबोधः विधिना सम्पादितः, तर्हि यस्य इच्छा अस्ति सः स्वयं प्रवर्तते एव। यस्य इच्छा नास्ति सः अत्र नैव निर्दिष्टः। कः अत्र कर्ता? स्वर्गकामः कर्ता, न तु ग्रामकामः, पुत्रकामो वा। यः पुत्रं वाञ्छति सः अत्र कर्ता इति वक्तुं न शक्यते। यः स्वर्गं वाञ्छति स एव कर्ता इत्येव नैयायिकेनापि वक्तव्यं। स्वर्गकामशब्दः अस्ति विधौ। तर्हि स्वर्गविषयककामनावानेव अत्र कर्ता। तस्य तु इच्छा अस्ति एव, कामना इति वेदेनैव उक्तम्। अतः इच्छा नास्ति, सः न प्रवर्तेत, अतः विधिना नूतनतया वक्तव्यमिति स्थितिर्नास्ति। कृतिसाध्यत्वं नाम पूर्वोक्तः अंशः कः आसीत्? कृतिसाधनीयत्वं। कृत्यायमंशः साधनीयः इच्छाभावेऽपि, अत्र तु इच्छा अस्ति एव। तर्हि एतादृशबोधः काम्यस्थले वक्तुं न शक्यते। नित्यस्थले वा नैमित्तिकस्थले वा वक्तुं शक्येत, काम्यस्थले अयमंशः न घटते। प्रकृतस्तु काम्यस्थले मास्तु भोः, प्रकृते अस्माभिर्निषेधस्थले चिन्त्यते। निषेधस्थले कृतिसाध्यत्वस्य बोधः लौकिक तादृश जन्यजनकभावप्रविष्टकृतिसाध्यत्वमादाय यदि विचारः क्रियते चेत् वैयर्थ्यमापादितं। निषेधस्थले तथा बोधो भवतु इति चेत् तत्रापि श्रमः अस्ति। किमर्थं? न कलञ्जं भक्षेदित्यनेन कलञ्जभक्षणात् निवृत्तिः वेदेन सम्पादनीया अस्ति। वस्तुतः ईश्वरस्य का इच्छा अस्ति? कलञ्जं न भोक्तव्यम् इत्यनेन कलञ्जभक्षणात् निवृत्तिः ईश्वरस्य अभिप्रेता अस्ति। अहं मीमांसकमतं त्यक्त्वा नैयायिकमते प्रविश्य वदन्नस्मि, यतोहि नैयायिकस्य मते दूषणमुच्यमानमस्ति इति कृत्वा। नैयायिकरीत्या कथमुच्यते? ईश्वरस्य एवम् इच्छा अस्ति, पुरुषाणां कलञ्जभक्षणात् निवृत्तिर्भवतु इति ईश्वरस्य इच्छा एवम्। अतः ईश्वरः किं वदति? न कलञ्जं भक्षेत् इति वदति। तर्हि यदि ईश्वरस्य तथा इच्छा अस्ति, वक्तुः तथा इच्छा अस्ति, वेदकर्तुः ईश्वरस्य तथा यदि इच्छा अस्ति, तर्हि कृतिसाधनीयत्वबोधः तत्र वक्तुं न शक्यते। विरोधः भवति किल? कलञ्जभक्षणात् निवृत्तिरप्यपेक्षते, ईश्वरः पुनः आज्ञापयति, आदिशति, कृत्य अयमंशः भवता साधनीयः इत्ययमंशोऽपि तत्र विरुद्धः भवति। निवृत्तिरपि इष्यते, कृत्य साधनीयमपि, इदं नैव सम्भाव्यते। निवृत्तिर्नाम तत्र अभावः, कृतेरभावः अस्ति भवति। कृत्य साधनीयः इत्यपि उच्यते, इदं परस्परं विरुद्धं। भावाभावयोः विरोधः जातः। पूर्वं तावत् तथा नास्ति। अत्र यः विरोधः, स्वर्गजनकत्वं, नरकजनकत्वम्, उभयजनकत्वं, सुखजनकत्वं, दुःखजनकत्वम्, इदं भावाभावयोर्विरोधो नास्ति। अत्र सुखजनकत्वं सुखजनकत्वाभावः इत्युक्तं चेत् भावाभावयोर्विरोधः अयं कथञ्चिदपि परिहार्यः एव भवति। अयं वक्तुमेव न शक्यते इति, परिहार्यः इति न, वक्तुमेव न शक्यते भावाभावयोर्विरोधः। अन्यथा अत्र तु स्वर्गजनकत्वं नरकजनकत्वमिति एकः पदार्थः उभयमपि जनयति। यथा घटः रूपं रसम् इत्येतत् उभयं जनयति, अत्रापि उभयं जनयति। श्रमः कः इत्येवं विरोधः परिहर्तुं शक्यते। तद्वदत्र विरोधः परिहर्तुं न शक्यते। यदि कृतिसाध्यत्वं नाम कृत्या साधनीयम्, इच्छाभावेऽपि कृत्या साधनीयत्वम् इत्यदि अर्थः उन्नीयते वैयर्थ्यपरिहारार्थम्, अयमंशः लोकतः न सिद्धः इत्येवम् अयमर्थः उन्नीयते
चेत् ईश्वरस्य या इच्छा अस्ति सा अस्माभिः न उपपादिता भवति नैयायिकमते। न कलञ्जं भक्षेदित्यनेन कलञ्जभक्षणात् निवृत्तिरप्यभिप्रेत। निवृत्तिस्थले कृतिर्न भवति, कृत्यभावो भवति। कृतिसाधनीयत्वबोधेन किम् अत्र विवक्षितं, कृत्यायमंशः सम्पादनीयः, तर्हि कृतिः आगतः, कृतिः प्रविष्टा, कृत्यभावोऽपि विवक्षितः, कृतिरपि विवक्षिता इत्येवं वक्तुं न शक्यते। अत्र महान् विरोधो भवति। यद्यपि ईश्वरेण कण्ठतः नोक्तं निवृत्तिः सम्पादनीय, निवृत्त्यंशः अत्र शब्दात् न प्रविष्टः अस्ति, नाम शब्दपात्तः नास्ति। निवृत्तिरूपार्थः शब्दोपात्तो नास्ति, प्रवृत्त्यभावो वा शब्दोपात्तो नास्ति, परन्तु तात्पर्यं तत्र अस्ति ईश्वरस्य इति कृत्वा तादृशकृतिसाध्यत्वबोधोन्नयनमपि कर्तुं न शक्यते। अतः एव ग्रन्थकारेण उक्तं न कथञ्चिदपि वैयर्थ्यपरिहारः, कथञ्चिदपि युष्माभिः वैयर्थ्यपरिहारः कर्तुं न शक्यते। अतः कृतिसाध्यत्वमित्यस्य कृतिसाधनीयत्वमित्यर्थं स्वीकृत्य अस्माभिरपि अत्र कृतिसाध्यत्वांशस्य वैयर्थ्यपरिहारः कर्तुं शक्यते। कथं ग्रन्थकारेण न कथञ्चिदपि वैयर्थ्यपरिहारः इति लिखितम् इति प्रश्नः न कर्तव्यः। तादृशः अंशः अपि तत्र भावाभावरूपविरोधसम्पादको भवति। ईश्वरस्य इच्छा तात्पर्यमनुसृत्य तथा तादृशविरोधसम्पादकः भवति इति कृत्वा तादृशार्थ उन्नयनमपि कर्तुं न शक्यते। अतः कथञ्चिदपि तत्र वैयर्थ्यपरिहारो न भवति इति कृत्वा तत्र लोकसिद्ध अनुवादकत्वं स्वीक्रियते चेदपि इष्टसाधनत्वस्थले वैयर्थ्यपरिहारः कर्तुं शक्यते। स्वर्गसाधनत्वादिकमादाय दृष्टान्तः एव अस्ति अस्माकं एतत् मधुविषसम्पृक्तान्न भोजनमिति सुखमपि जनयति दुःखमपि जनयति। अधिकमेव तत्र दुःखमस्ति, मरणादिसम्पादनमस्ति इति कृत्वा पुरुषाणां निवृत्तिः, तत्रापि अधिकमेव नरकं कल्प्यते। इत्येवं रीत्या तत्र इष्टसाधनत्वस्य यः विधिबोधितस्य इष्टसाधनत्वस्य ज्ञातविषयत्वात् विधिबोध्यत्वम् एव तत्र ईषत् अज्ञातज्ञापकत्वभङ्गः स्यात् विधेः। तस्मात् तत्र विसृजन्यायेन स्वर्गः कल्पनीयः इत्येवम् आपादनं दत्तम्। अतः भवन्मते अयं दोषः अस्ति, इष्टसाधनत्वं विध्यर्थः इति यदि स्वीक्रियते अयं दोषः भवतां मते निषेधस्थले भवति इत्येवं पूर्वमष्टौ कार्यकरणभावाः आपादिताः। ते लोकानुभवानुरोधेन वारयितुं शक्यन्ते, प्रामाणिकाः ते कार्यकरणभावाः इति यदि वदेयुः तर्हि निषेधस्थले भवताम् अयं श्रमः स्यात् इत्यापादनं दत्तम्। अस्य व्याख्यानं श्वः भवतु। नमस्कारः।